ॐ मनोज्योतिर्जुषतामाज्यस्य बृहस्पतिर्यज्ञमिमं तनोतुरिष्टं यज्ञगुं समिमं दधातु विश्वदेवासैहमादयन्तामों प्रतिष्ठ ॐ हृदयाय नमः ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासं जह्वा इव पर्वया मुज्जिहानाः प्रभानवः शिश्रदेनाकमच्छ ॐ शिरसे स्वाहा ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्राजमतिथिं जनानामसन्ना पात्रं जनयन्त देवाः ॐ शिखायै बखट् ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृदेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानु देवा मदन्तु ॐ कवचाय हुम् ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्वात् सम्बाहुभ्यां दमति सम्पतत्रेर्द्यावा भूमि जनयन् देव एकः ॐ नेत्रत्रयाय बखट् ॐ मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वैखुरीरिखः मानो वीरानुद्रभामिनो बथिरेहमिक्मन्तः सदमित्वा हवामहे ॐ अस्त्राय फट् ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नम् पद्मासीनं समन्तास्तुतममरगणैर्व्यग्रकीर्तिं वसानं विश्वाद्यं विश्वबन्धं निखिलभयहरां पञ्चवक्त्रं त्रिनेत्रम् ॐ श्री गणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम। अथ श्रीरुद्रे प्रथमोऽध्यायः। श्रीगणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम। आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बिर्हति स्निहा ककुशुचिभिः सम्यन्तु त्वा द्विपदाजा चतुष्पदा स्त्रिपदाजा सखट्पदाः विसन्दाजा ससन्दाः शुचिभिः सम्यन्तु त्वा सहस्तोमाः सहसन्दस आवृतः सह परमारिघयः सप्तदेव्याः पूर्वेखां पन्था मनुदृश्य धीरा अन्माले वीरे रथ्यो नरस्मिन् यज्जागर्तो दूरमुदेति देवन्तदुसुप्तस्य तथैवेति दूरङ्गमं ज्योतिखां ज्योतिरेकान्तन्मे मनः शिवसङ्कल्पमस्तु
येन कर्माण्यपशो मणिक्षीणो जने क्रीडन्ति विदथे कुदीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो कीर्तिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् निर्जः श्याम जजु गुंखि यस्मिन् प्रतिष्ठिता रथनाभा विवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिव जन्मनुख्यान्ये नीयते विसुर्वाजिन इव यत्प्रतिष्ठं जदजिरं जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु इति श्रीरुद्रे प्रथमोऽध्यायः। अथ श्रीरुद्रे द्वितीयोऽध्यायः। हरिः ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रवात् स भूमिगुं सर्वतस्पृतात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यक्षवाभ्यं भूतामृततस्येशानो यदन्येन तिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयेत् पुरुषः पादोस्येह भवत् पुनः ततो विख्वं व्यक्रामत्शासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अच्चरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वभूतः संवृतं बृहदाज्यम् पशुष्टां चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वभूतरेचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजु तस्मादजायत तस्मादश्वाजायन्त जे केचो भयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं यज्ञं वरेहि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च जे यत्पुरुषं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जदेश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रदायुष्य प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तो शासीदाज्यं ग्रीक्मैद्मः शरदविः सप्ताशासन् परिदः स्त्रीः सप्तसमिदः कृताः जेवाद्यजन्तन्वा अवदन् पुरुषं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विभवद्रुपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव वदित्याति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिशरदि गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा यो देवेभ्यः आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुषाय ब्रह्मये
रुचं ब्रह्मन् जनयन्तो देवा अग्रे तदब्रुवन्नः जस्ते ब्रह्मां जो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमस्सिनो व्यात्तम् इष्णन्निखाणामुं मयिखाण सर्वलोकं मयिखाण इति श्रीरुद्रे द्वितीयोऽध्यायः। अथ रुद्रे तृतीयोऽध्यायः। हरिः ओम् आसुः शिशानो वृषभो नवीमो घना घनः चोवनचरिखणी नाम संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुष्यवनेन विष्णुना तदिन्द्रेण जयत तत्सहदं जुदो नर इकुहस्तेन वृक्णा सैगुहस्तैः शनिखङ्गि बिर्वसि सगुंसृष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपा बाहुशुद्धुक्रधन्वा प्रतिहिता बृहस्पते परिदीया रथेन रक्षोहा मित्राङ्गपवादमानः प्रभञ्जनत्सेनाः परमिर्णो जुदा जयन्नस्माकमेद्यविता रथानां बलविज्ञायस्तवीरः परवीरः सहस्वान्नाजी सहमानउग्रः अविवीरो अविसत्ता सहोजा जयत्रमिन्द्ररथमातिष्ठ गोवीत गोत्रभिदं वज्रबाहुञ्जयन्तमस्मपिर्मणन्तमोजसा इमगुं सजाता अनुवीरद्मिद्रगुं सखायो अनुसगुं रवद्दम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्यवनः पृतनाखाद्योऽस्माकगुंसेना अवतुत्पर्युत्सु इन्द्रासान्नेता बृहस्पति दक्षिणा जज्ञगुं पुरयेतु सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्तग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्द उग्रह्म महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्तात् उद्यरेखयमघवन्नाजुधान्युत्सत्त्वनां मामकानां मनागुंसि उद्यत्रहन्नाजिनां बाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्रः समिते खुद्दवजे खोस्माकं जायिखवस्ता जयन्तु अस्माकवीराः उत्तरे भवन्तोऽस्मान् उदेवा अवताहवेगु अमीक्षाञ्चित्तं प्रतिलोहयन्ति गृहाङ्गन्या परे परेहि अविप्रेहि निर्दहेत्सु शोकैरन्देना मित्रास्तमसा सचन्दामः अवसृष्टा परापतसरभ्ये वर्मसगुंसिते गच्छा मित्रान् पर्पद्य सोमामीखां कञ्चनो मिखः प्रेता जयता नर इन्द्रो वः शर्मजच्छतु उग्रावः सन्तु बाहवो नादृख्या यथा सदा असोजासेना मरुतः परेखामभ्येति न ओजसा स्पर्धमाना ताङ्गुहत तमस प्रवृतेन यथामि अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तस्मान्नुदेवा मदन्तु इति श्रीरुद्रे तृतीयोऽध्यायः। अथ श्रीरुद्रे चतुर्थोऽध्यायः।
हरिः ओं बिभ्राट् बिभ्रत् पिबतु सौम्यं मध्वा युद्धध्यज्ञपता बविर्हुतं वातजूतो जो अभिरक्षतित्मना प्रजाः पुपोखपुरुदा विराजति उदुत्यन् जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरण्यन्तं जनाम् अनु त्वं वरुण पश्यसि दैव्याबद्धर्यु आगतगुं रथेन सूर्यत्वचा मध्याजज्ञगुं समञ्जाथे तं प्रक्नथा जम्बेनश्चित्रं देवानां तं प्रक्नथा पूर्वथा विश्वथे मथा ज्येष्ठथा तिम्बरेहिखिदगुं सुर्विदं प्रतीचीनं व्रजनन्दो हसे धुनिमासुन् जयन्तमनुजा सुवर्धसे अयं वे नश्चोदयस्पृश्निगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपागुंसङ्गमे सूर्यस्य शिशुन्न विप्रा मतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्थस्तु कस्य आन इडाभिर्विदथे सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिवित्ते मनीखा यद्यकच्च वृत्रिहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वशे तरणीर्विश्वधरि सतो ज्योतिष्कृदसि सूर्य विश्वमाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं संजभार यदेदयुक्तहरितः सदस्थादाद्रात्रिवासन्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं किर्णुते द्यौरूपस्ते अनन्तमन्यदुर्शब्दस्य पाजः कृष्णमन्यध्वरितः संभरन्ति वणमहां असि सूर्य वडादित्यमहां असि महस्ते सतो महिमा पनस्यते द्वादेवमहां असि वत्सूर्यस्रवसा महां असि सत्रादेवमहां असि मन्नादेवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्य विश्वेदिन्द्रस्य भक्षत वसु निजाते जनमान ओजसा प्रतिभागन्नदीधिम् अद्या देवा उदित्रा सूर्यस्य निरगंहसः पिप्रीता निरबद्धात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेना देवो जातिभुवनानि पश्यन् इति श्रीरुद्रे 4थोऽध्यायः।